ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, भगवन्तः रसराजप्रभवः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः भवन्तस्सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं चैत्रमासे कृष्णपक्षे चतुर्थ्यां गुरुवासरे एतदनुसारम् एप्रिल मासस्य 17 दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्र अवसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषाम् एकतन्त्रेण स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकम् अस्माभिः एतस्याः यात्रायाः मङ्गलारम्भः विधीयते। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः स्वगुरोः स्मरणं कृत्वा स्वगुरुं स्मृत्वा विवेकचूडामणिरिति दार्शनिकग्रन्थस्य प्रणयनं कुर्वन्ति। भगवत्पादानां श्रीमच्छङ्कराचार्याणां गुरवः सन्ति गोविन्दपादाचार्याः। नर्मदातटे गुरुशिष्ययोः सङ्गमः सञ्जातः। अद्भुता सा कथा वर्तते यद् भगवत्पादाः नर्मदातटे कया रीत्या स्वगुरुं मिलितवन्तः, कया रीत्या गुरुणा अनुग्रहः कृतः, एवं च कया रीत्या भगवत्पादैः इयं परम्परा प्रसृता। एवं च भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् अयम् अन्तिमः ग्रन्थः अस्ति विवेकचूडामणिः। एतदपि एकं प्रसिद्धं कथनं वर्तते। एतस्मात् पूर्वं बहवः ग्रन्थाः भाष्यानि च लिखितानि, किन्तु अन्तिमग्रन्थरूपेण विवेकचूडामणिरिति ग्रन्थः
प्रदत्तः। तर्हि अत्र एकस्मिन् ग्रन्थे एव अन्येषां ग्रन्थानां सारतत्त्वं निरूपितं वर्तते इति कथनमस्ति विदुषां, तत्त्वचिन्तकानां। तर्हि अत्र वासनात्यागविधिः इति प्रकरणे मुक्तेः एकं लक्षणं प्रदत्तम् अस्ति। एका मुक्तिः भवति जीवन्मुक्तिः, एका मुक्तिः भवति जीवमुक्तिः, एका मुक्तिः भवति ब्रह्ममुक्तिः। तद्वदेका सदेहमुक्तिः, एका विदेहमुक्तिः। एवं प्रकारेण मुक्तिविषयेपि अस्माकं शास्त्रेषु बहुधा कथितं, बहुभिः कथितं। तर्हि कदाचित् प्रश्नः भवति, एतस्मिन् ग्रन्थे मुक्तिविषये तदुक्तम्, एतस्मिन् ग्रन्थे मुक्तिविषये तदुक्तं। तर्हि सर्वं भ्रान्तियुक्तमस्ति वा यथार्थकथनमस्ति? तर्हि भ्रान्तियुक्तं कथनं शास्त्रेषु न भवति, भ्रांति निवारणात्मकं कथनं शास्त्रेषु भवति। अर्थात् तदेव शास्त्रं यत्र भ्रांति निवारणं भवति, मुक्तिलाभः भवति। तर्हि एकस्मिन् ग्रन्थे मुक्तिविषये यदुक्तं तस्मात् भिन्नं द्वितीयग्रन्थे मुक्तिविषये उक्तम् इति न। तस्मिन् ग्रन्थे उक्तं तद्मुक्तिविषयकं कथनमपि योग्यम्, एतस्मिन् ग्रन्थे मुक्तिविषये यदुक्तं तदपि योग्यम्। किन्तु कः कथयति, केन ग्रन्थेन कथयति, तद् महत्वपूर्णं वर्तते। तदेव शास्त्रमस्ति। शास्त्रशब्दस्य बहवः अर्थाः भवन्ति, शास्त्रस्य बहूनि प्रयोजनानि सन्ति, किन्तु एकं प्रयोजनमस्ति मोक्षलाभः। येन ग्रन्थेन मोक्षलाभः भवति सः ग्रन्थः शास्त्रम्। तर्हि अत्र भगवत्पादाः पुनः मुक्त्यै, सदेहमुक्त्यै यत् निरूपयन्ति तदस्माभिः श्रूयते, चिन्त्यते। ज्ञाते वस्तुन्यपि बलवती वासनानादिरेषा, कर्ता भोक्ताप्यहमिति दृढा यास्य संसार हेतुः। प्रत्यग्दृष्ट्यात्मनि निवसता सापनेया प्रयत्नान्, मुक्तिं प्राहुस्तदिह मुनयो वासनातानवं यत्। इदं पद्यं, यत् पद्यं द्वयोः विषयोः निरूपणं करोति। अत्र द्वौ विषयौ स्तः। एकः विषयः अस्ति वासनात्यागः, द्वितीयः विषयः अस्ति वासनात्यागानन्तरं या स्थितिः सा स्थितिः मुक्तिः। अत्र वासनात्यागः अर्थात् किं? तर्हि अहंता ममता इति वासना, कर्तृत्वभावः भोक्तृत्वभावः इति वासना। वर्तमानकाले अस्माभिः वासना शब्दस्य अर्थः भिन्नरीत्या विचार्यते, किन्तु शास्त्रदृष्ट्या वासना शब्दस्य अर्थः भवति अहंता ममता। तर्हि एतयोः द्वयोः त्यागः मुक्तिः। मनुष्यः जीवति, किन्तु तस्मिन् समये एव तस्मिन् कर्तृत्वभावः नास्ति, भोक्तृत्वभावः नास्ति, अहंता नास्ति, ममता नास्ति। अर्थात् प्रथमा विभक्तिः नास्ति, षष्ठी विभक्तिः नास्ति। अहंता इति प्रथमा विभक्ति, ममता इति षष्ठी विभक्तिः। एतयोर्द्वयोर् निवारणं भवति चेत् मनुष्यः बहु शान्तिम् अनुभवति। अनुभवः कर्तव्यः भवद्भिः। एकस्मिन् दिवसे
प्रतिदिनं भवति, अस्माकं जीवने आगच्छति चेद् वरं, किन्तु एकस्य दिवसस्य अनुभवः अपि पर्याप्तः एतद् ज्ञातुं। यदि एकस्मिन् दिवसे अस्माभिः एतादृशः अनुभवः क्रियते चेत् पुनः अस्माकमेव कदाचित् मनोरथः भविष्यति यद् मया द्वितीये दिवसे अपि अयम् अनुभवः कर्तव्यः वर्तते। कः अनुभवः? तर्हि अहन्तारहितं जीवनं वा अहन्तारहितः दिवसः, ममतारहितः दिवसः। तर्हि ममता शब्दस्य अर्थः पद्मपुराणे प्रदत्तः वर्तते। ममता अर्थात् किम्? अहंता अर्थात् तु अहं करोमि इति भावः इति अहंता भवति, किन्तु ममता शब्दस्य अर्थः का भवति? तर्हि पद्मपुराणे तस्य लक्षणं प्रदत्तं वर्तते। मम माता मम पिता ममेयं गृहिणी गृहम् एतदन्यत् ममत्वं यत् समोहः परिकीर्तितः। अत्र मम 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 इति यत् क्रियते सः मोहः, सा ममता। इयं मम माता अस्ति, अयं मम पिता अस्ति, इयं मम गृहिणी अस्ति, इदं मम गृहमस्ति, इदं मम वस्त्रमस्ति, इदं मम यन्त्रमस्ति। यत्र अधिकारः, अधिकारस्य आरोपणम् इति ममता। सामान्यतया एतदुक्तम्। तद्वत् अहंता विषयेपि अस्माभिः आदीनं यदि अस्माभिः साक्षीभावेन स्वमूल्याङ्कनं क्रियते चेत् कुत्र कुत्र अस्माकम् अहंता आगच्छति, कुत्र कुत्र च अस्माकं ममता अस्ति। अयं मम पुत्रः अस्ति, इयं मम पुत्री अस्ति, इदं मम भवनमस्ति। एवं प्रकारेण यत्र ममत्वम् आगच्छति तत्र ममता अस्ति। यः अस्माभिः इयमेव चर्चा कृता आसीत्। तर्हि अहंतारहितं जीवनं ममतारहितं जीवनम् एव मुक्तिः। कर्तृत्वभावरहितं जीवनं भोक्तृत्वभावरहितं जीवनम् इति मुक्तिः इति अत्र भगवत्पादाः निरूपयन्ति। वासना तानवम्, अत्र अयमेकः शब्दः नूतनः वर्तते। वासना तानवम् अर्थात् वासना निवारणं, वासना निराकरणं, वासनायाः अपनयनं, वासनायाः त्यागः, अयमेव त्यागः। यथा अस्माभिः उदाहरणं ज्ञातं विदेहराजजनकस्य। मिथिलायां प्रदग्धायां न मे दहति किंचन। इयं स्थितिः कदा आगच्छति? वर्तमानकाले अस्माभिः लोकापवादात् भयम् अनुभूयते इति कृत्वा कदाचित् इयं स्थितिः आगच्छति चेदपि वयं न कुर्मः। विषयः सः क्लिष्टः अस्ति, कठिनः अस्ति इति कृत्वा अहं तत्र इदानीं न गच्छामि, किन्तु अत्र लोकापवादात् भयम् इति अस्ति। तेन कारणेन कदाचित् कश्चित् मुक्तपुरुषः अपि तां क्रियां करोति। तां क्रियां नाम कां क्रियां? तर्हि कर्तृत्व भोक्तृत्व भावयुतां क्रियां, अहंता ममता युतां क्रियां करोति। वर्तमानकाले अस्माभिः इदम् अवलोक्यते। उदाहरणार्थम् एकं कथयामि, येन तथा न भवेत् यद् क्लिष्टः विषयः अस्ति, कठिनः विषयः अस्ति, एवं विचार्य अनेन त्यज्यते। तर्हि येन सम्यक् प्रकारेण भगवद्गीता पठिता अस्ति, तत्रापि विशेषतः द्वितीयोऽध्यायः अधीतः। तर्हि भगवद्गीतायां द्वितीयाध्याये आत्मनः स्वरूपम् आगच्छति। तत्र केचन श्लोकाः सन्ति।
येषां श्लोकानाम् अध्ययनेन ज्ञानेन आत्मस्वरूपं किम् इति स्पष्टं भवति। तर्हि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो यमदाह्योऽयमक्लेद्यो शोष्येव च नित्यः सर्वगतस्थाणुरचलोऽयं सनातनः यद् आत्मस्वरूपम् अस्माभिः ज्ञातं जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्माद् परिहार्यर्थे न त्वं शोचितुमर्हसि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। एवं प्रकारेण ये श्लोकाः सन्ति तेषां श्लोकानां तात्पर्यार्थः कः एतत् सर्वं वयं जानीमः। तथापि कदाचित् अस्माकं कुटुम्बपरिवारे कस्यचित् निधनं भवति मृत्युः भवति एतेषां श्लोकानां ज्ञानम् अस्ति। ज्ञानानुसारं यदि अस्माकं स्थितिः स्थिरा वर्तते स्थितप्रज्ञता अस्ति एवं च एतद् ज्ञानमस्ति यद् यस्य जन्म अस्ति तस्य मृत्युः अस्ति। अत्र क्रन्दनस्य रोदनस्य विलापस्य किं स्थानं किमर्थमिदम् एतत् सर्वं सः जानाति नाम येन भगवद्गीता अधीता सम्यक् प्रकारेण अधीता बहुधा श्रुता सः जानाति। तथापि कुटुम्बपरिवारे निकटे कश्चित् जीवः भवति सः जीवः भगवद्धाम प्राप्नोति चेत् सः पुनः आक्रन्दपूर्वकं रुदति। किमर्थं यदि अत्र मम रोदनं न स्यात् चेत् अन्यजनाः किं विचारयेयुः यद् अयं कठोरः एतस्य गृहस्य एकः सदस्यः एकः जनः एकः जीवः इदं शरीरं त्यक्त्वा एतावन्ति वर्षाणि अत्र यापयित्वा गतः तथापि शोकः नास्ति। तर्हि अन्ये तथा न विचारयेयुः इति कृत्वा सः रुदति। केनचित् एकेन भावेन कदाचित् आगच्छति रोदनम् आगच्छत्यपि एवमेव नास्ति यत् सः स्थिरः अस्ति कठोरः अस्ति। किन्तु अस्माभिः एतद् अवलोकितमस्ति संसारे कदाचित् तस्मिन् समये स्थितिः तादृशी भवति पुनः एतद् भगवद्गीता विषयकं ज्ञानं तस्मिन् समये विस्मर्यते। स्वयं भगवान् इच्छति यद् अयं विस्मरणपूर्वकम् एतस्मिन् समये यः सांसारिकः भावः अस्ति तस्य भावस्य अनुसरणं कुर्यात् इति कदाचित् परमात्मना अपि कल्पितम् इति कृत्वा तस्मिन् समये एतद् ज्ञानं विस्मर्यते। परमात्मा एव कथयति मत्तस्मृतिर्ज्ञानम् अपोहनं च भगवद्गीतायां 15 तस्मिन् समये कदाचित् अस्माभिः विस्मर्यते। पश्चात् उपवेशनं भवति सर्वेपि जनाः आगच्छन्ति एवं च उपविश्य पृच्छन्ति किं जातं केन कारणेन गताः इमे महानुभावाः। तर्हि पुनः पूर्वस्मृतीनां संस्मरणं भवति वा संस्मरणानि भवन्ति चेत् पुनः अस्माकं हृदि एकम् आक्रन्दनं भवति यद् अनेन प्रकारेण तेन सह अस्माभिः समयः यापितः तस्य स्मरणं भवति इति कृत्वा आक्रन्दनं चलति कदाचित् कण्ठावरोधः भवति। किन्तु अत्र भगवत्पादाः कथयन्ति अहंता ममता इत्यनयोः त्यागः कर्तृत्व भोक्तृत्व भावः इत्यनयोः त्यागः एव मुक्तिः। कारणं सैव वासना वासनायाः स्वरूपम् अत्र कर्तृत्व भोक्तृत्व भावेन निरूपितं वर्तते। यः मनुष्यः बोधं प्राप्नोति कारणं शास्त्रस्य बोधः मनुष्यं शक्तिसम्पन्नं करोति। किमर्थं शास्त्राणि तर्हि विपत्तिकाले कया रीत्या जीवनं यापनीयं तदर्थं शास्त्राणि। वैभवपूर्णं जीवनं यापनीयम् अस्ति चेत् शास्त्राणाम् आवश्यकता नास्ति। किन्तु जगतः एकः स्वभावः अस्ति यत् सदा सर्वदा कस्यापि मनुष्यस्य जीवनं वैभवपूर्णं न भवति। अद्य सुखमस्ति चेत् श्वः दुःखम् आगमिष्यत्येव, श्वः दुःखमस्ति परश्वः सुखम् आगमिष्यत्येव। चक्रवत् परिवर्तन्ते दुःखानि च सुखानि च। सुखदुःखयोः चक्रं क्रमेण चलत्येव। तर्हि किं कर्तव्यं?
तर्हि दुःखकाले शास्त्राणि सहायकानि भवन्ति। यदा अस्माकं जीवने दुःखम् आगच्छति, विलापः भवति, तदानीं स्थिरतां प्राप्तुम् अस्माभिः रामायणस्य अध्ययनं क्रियते। वयं रामायणं पठामः वा कश्चित् रामायणम् उपदिशति। रामायण उपदिशति नाम भगवतः श्रीरामचन्द्रस्य जीवने अपि वनवासः आसीत् चेत् अस्माकं जीवने तु पुनश्च भगवतः रामचन्द्रस्य जीवने 14 वर्षात्मकः कालः दुःखात्मकः आसीत्। अस्माकं जीवने तु 14 वर्षाणि न जातानि, तथापि विलापः क्रियते। कीदृशः त्वम्? आश्वासनं दीयते शास्त्रेण। शास्त्रस्य इदं कार्यं, महापुरुषाणाम् इदं कार्यम्, अस्माकं परम्परायाः इदं कार्यं। यदा यदा दुःखम् आपतति तदा तदा शास्त्राणि आगच्छन्ति, एवं च आश्वासनं यच्छन्ति। एकमपि दुःखं तादृशं नास्ति यस्य दुःखस्य अपनयनाय दूरं कर्तुं शास्त्रेण कश्चित् उपदेशः न दत्तः स्यात्। अर्थात् सर्वेषामपि दुःखानाम् आश्वासनं शास्त्रेषु अस्ति। श्रीमद्भागवत महापुराणे 6 स्कन्धे चित्रकेतुः सन्ततिः नास्ति, पीडिता अस्ति। पश्चात् कदाचित् भगवतः कृपा प्रसादेन सन्ततिः सम्प्राप्ता, पुनः सः पुत्रः दिवङ्गतः। तर्हि पुत्र वियोगे बाल्यावस्थायामेव परमात्मना पुत्रः प्रदत्तः, पुनश्च केनचित् व्याजेन केनचित् कारणेन सः पुत्रः, तस्य पुत्रस्य निधनं जातं, मृत्युं गतः। पश्चात् विलपति चित्रकेतु। तस्मिन् समये तत्र देवर्षि नारदः आगच्छति, एवं च उपदिशति, किमर्थं रोदिषि? तर्हि पुत्रस्य दुःखमस्ति, सन्ततेः दुःखमस्ति, माहात्म्ये एव आत्मदेवः रुदति, मम सन्ततिः नास्ति। तर्हि पुनः सः सन्यासी तत्र उपदिशति। तर्हि संसारे जन्मनः आरभ्य मृत्युपर्यन्तं ये केचन दिवसाः परमात्मना निर्धारिताः सन्ति, तेषु दिवसेषु आदिदैविकम्, आदिभौतिकम्, आध्यात्मिकम् इति 3 दुःखेषु सर्वेषामपि दुःखानां समाहारः सञ्जातः। अर्थात् सर्वाण्यपि दुःखानि एतेषु 3 स्थानेषु समागतानि। अर्थात् तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः इति वयं वदामः। अत्र सर्वाण्यपि दुःखानि, शारीरिकं दुःखं भवतु, मानसिकं दुःखं भवतु, कायिकं दुःखं भवतु, सांसर्गिकं दुःखं भवतु, धनविषयकं, पुत्रविषयकं, पत्नीविषयकं, अज्ञानविषयकं दुःखमस्ति चेदपि भगवान् कथयति। तर्हि दुःखस्य समये शास्त्रम् एव अस्माकं महदाश्वासनमस्ति। अन्यथा शास्त्राणां का आवश्यकता? यदि जीवः भवने अस्ति, एवं च शास्त्रं पठति, परमात्मना महती कृपा भवति। किन्तु यदा सः जीवः वने भवति चेत् अवश्यं शास्त्रं संस्मरति। इदमेव कार्यं शास्त्रस्य वर्तते। तर्हि अत्र अहंता ममता कर्तृत्व भोक्तृत्व भावयुता या वासना अस्ति, सा वासना बहु सूक्ष्मा अस्ति। सावधानतया अस्माभिः स्वजीवन दर्शनं क्रियते चेत् तदानीं ज्ञातुं शक्यते। नान्यथा कस्य जीवने कुत्र कुत्र केन प्रकारेण वासना अस्ति इति ज्ञानं भवति अस्मासु, किन्तु मम जीवने कुत्र अस्ति तद् ज्ञानं न भवति। मनुष्यस्य अयं स्वभावः। अन्यः कश्चित् केनचित् कारणेन रुदति, साक्षात् अस्माकं मनसि विचारः आगच्छति, अत्र अहंता अस्ति, ममता अस्ति इति कृत्वा अयं रुदति। किन्तु तादृशमेव अस्माकं जीवने भवति चेत् पुनः तद् न स्मर्यते। यदत्र मम कर्तृत्वभावः मां पीडयति, अत्र मम भोक्तृत्वभावः मां पीडयति, तेन कारणेन अहं दुःखी अस्मि इति आत्ममूल्याङ्कनं न भवति। भवति चेत् वरम्, अनुग्रहः, किन्तु न भवति। तस्मिन् समये विस्मर्यते। परोपदेशे पाण्डित्यं,
सर्वेषां सुकरं नृणाम् अन्यस्मै उपदेशः देयः भवति चेत् अस्माकं पाण्डित्यं भवति। तर्हि अत्र एकम् उदाहरणं स्मर्यते। परोपदेशे पाण्डित्यं सर्वेषां सुकरं नृणाम् इत्यस्मिन् सन्दर्भे एकः राजा आसीत्। तस्य एकः एव पुत्रः आसीत्। केनचित् कारणेन बाल्यावस्थायामेव सः पुत्रः दिवङ्गतः। राजा बहु विलपति। प्रजाजनाः आगत्य आश्वासनं यच्छन्ति, किन्तु राजा अस्ति। प्रजाजनानां श्रुत्वा आश्वासनं भवेत् तादृशी तस्य मनस्थितिः नासीत्। एकः एव पुत्रः, पुनश्च उत्तमः सुन्दरः सर्वगुणसम्पन्नः एतादृशः पुत्रः। पश्चात् केनचित् एकेन प्रजाजनेन विचारितं यदस्माकं राज्यस्य निकटे वने एकः सन्यासी निवसति। सः बहु उत्तमः ज्ञानी अस्ति। यदि सः आगच्छति एवं च आत्मोपदेशं ददाति, कदाचित् एतस्य नृपस्य दुःखनिवारणं भवेत् इति विचिन्त्य कश्चित् आहूतवान्। सः सन्यासी आगतः। आगत्य या स्थितिः आसीत् सा स्थितिः ज्ञाता। एवं च सः सन्यासी नृपम् उद्दिश्य उक्तवान्, आत्मनः स्वरूपं किम् इति एतत् सर्वं निरूपितं। कोऽयमात्मा, एवं च शरीरं किम्। तर्हि श्रीमद्भागवत महापुराणे यथा दशमस्कन्धे प्रथमेऽध्याये वसुदेवः अपि कंसमुद्दिश्य कथयति, मृत्युर्जन्मवतां वीर देहेन सह जायते अद्य वाब्दशतान्तेर्वा मृत्युर्वै प्राणिनां ध्रुवः। तर्हि अद्य मरणं भवतु वा शतवर्षानन्तरं मरणं भवतु, मृत्युस्तु भविष्यति। सर्वेषाम् अस्ति। यथा मम अस्ति तथा तव अस्ति, तद्वत् एतस्य आसीत्, सः गतः। बहु सम्यक् प्रकारेण सन्यासिना सः राजा उपदिष्टः। तद् ज्ञानं श्रुत्वा राजा स्वस्थः जातः। ओ, इदं वास्तविकं ज्ञानम् अस्ति, सत्यम्। पश्चात् राजा एतस्मात् दुःखात् मुक्तः जातः। तदनन्तरम् एकवारं तादृशं जातं, सः सन्यासी यस्मिन् वने निवसति स्म तत्र तेन सह तस्य कुटीरे एका अजा आसीत्। अजा सन्यासिना सह तत्रैव वसति। कालक्रमेण तस्याः अजायाः मृत्युः जातः। इदानीं सः सन्यासी विलपति। तत्र ये आगच्छन्ति ते विचारयन्ति, अयं सन्यासी तु बहु ज्ञानी अस्ति, अन्यस्मै उपदेशं ददाति, यत् यस्य जन्म अस्ति तस्य मृत्युः अस्ति। तर्हि इयम् अजा मृता चेदिदानीं किमर्थम् अयं सन्यासी विलपति। शनैः शनैः सा वार्ता राजभवनं गच्छति। एवं च सः नृपः एतस्मिन् विषये ज्ञातवान् यद् यः सन्यासी अत्र आगतः स एव सन्यासी इदानीं तस्य तु सन्ततिः नासीत्, तस्य संसारः नासीत्, पत्नी नासीत्, किन्तु तस्य आश्रमे एका अजा आसीत्। सा अजा दिवङ्गता। इदानीं सः सन्यासी विलपति। नृपः विचारयति, मम विपत्तिकाले, मम दुःखकाले, मम सङ्कटकाले यदा मम धैर्यच्युतिः सञ्जाता तस्मिन् समये सः सन्यासी आगतः, माम् उपदिष्टवान्। इदानीं मम दायित्वमस्ति, मया गन्तव्यम्। सः राजा गच्छति, आश्रमं गच्छति, वनं गच्छति, यत्र सन्यासी निवसति। सः सन्यासी तत्रैव खिन्नः अस्ति, उद्विग्नः अस्ति, दुःखी अस्ति, विलपति, प्रलपति, रुदति। नृपः आगत्य
वदति, भो महाशय, हे महापुरुष, किमर्थं विलापः? भवतः ज्ञानेन मम एकस्यैव पुत्रस्य यत् निधनं जातं तस्मिन् समये अहं स्थिरतां प्राप्तवान्। इयं तु अजा आसीत्, रक्तसम्बन्धः अनया सह भवतः नासीत्, तथापि अत्र विलापः किमर्थम्? इदानीं दुःखं कर्तव्यं। मयि यद् दुःखम् आपतितं तस्मिन् समये भवतः ज्ञानेन उपदेशेन अहं स्थिरतां प्राप्तवान्। इदानीं किमर्थं भवान् दुःखी भवति? सः सन्यासी एकमेव वाक्यं वदति तस्मिन् समये मया उपदेशः प्रदत्तः, तस्मिन् समये कारणम् एकमेव आसीत् यत् सः तव पुत्रः आसीत्, किन्तु इयं मम अजा आसीत्। तर्हि यत्र ममता आगच्छति तत्र दुःखम् अस्ति, एवं च सा एव वासना अस्ति इति अत्र कथनस्य बीजं, तात्पर्यम्। तर्हि सूक्ष्मस्वरूपेण कुत्रचित् निवसति, पुनः पुनः शास्त्रश्रवणेन, शास्त्रज्ञानेन, आत्मबोधेन एतस्य निवारणं भवति। यत् प्रतिदिनम् अस्माभिः स्नानं क्रियते, नान्यथा प्रतिदिनं स्नानस्य का आवश्यकता? तर्हि आदिनम् अस्माकं शरीरं मलयुक्तं कदाचित् भवति, स्वेदयुक्तं भवति इति कृत्वा अस्माभिः प्रतिदिनं प्रातः स्नानं कृत्वा, प्रातः स्नात्वा पुनः स्वच्छं क्रियते, शुद्धं क्रियते। स्वच्छमेव क्रियते, शुद्धं तु न भवति। सबाह्याभ्यन्तरशुचिः एवं प्रकारेण कदाचित् अपवित्र पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। एवं प्रकारेण श्लोकानुसारं गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु, एतत् सर्वम् उक्त्वा अस्माभिः स्नानं क्रियते, शरीरशुद्धिः क्रियते। किन्तु अद्भिर्गात्राणि शुद्ध्यन्ति, मनस्सत्येन शुद्ध्यति, विद्या तपोभ्यां भूतात्मा बुद्धिर्ज्ञानेन शुद्ध्यति। केन किं शुद्धं भवति? तदर्थं तर्हि बुद्धिर्ज्ञानेन शुद्ध्यति। किमर्थं प्रातः ज्ञानोपार्जनं? कारणम् अनेन ज्ञानेन अस्माकं बुद्धिः शुद्धा भवेत्, तदर्थम् इयं यात्रा वर्तते। कारणं प्रतिदिनम् अत्र ममतायाः, अहंतायाः, कर्तृत्वभावस्य, भोक्तृत्वभावस्य जागरणं भवति। तेन कारणेन वासना वृद्धिर्भवति इति कृत्वा अस्माकं मुक्तेः अनुभवः शिथिलः भवति। सः मुक्तेः अनुभवः शिथिलः न भवेत्, दृढः भवेत्। तदर्थं ज्ञानयात्रा किमर्थं? प्रतिदिनं किमर्थं ज्ञानं? का आवश्यकता? तर्हि अद्य प्रातः अस्माभिः पुनः एतद् ज्ञानं प्राप्तं, श्रुतं च दृढं कृतं चेत् अयं दिवसः तु ममतारहितः भविष्यति, अहंतारहितः भविष्यति। एतस्मिन् दिवसे तु कर्तृत्वभावः नागमिष्यति, भोक्तृत्वभावः नागमिष्यति। एवं च अद्य दिने अहं मुक्तेः अनुभवं करोमि, करिष्यामि च। तर्हि एवं प्रकारेण प्रतिदिनस्य, यथा कश्चित् दरिद्रः यस्य पार्श्वे अधिकं धनं नास्ति, सः किं करोति? प्रतिदिनं कार्यार्थं गच्छति, प्रतिदिनं कार्यं कृत्वा आगच्छति। अर्थात् प्रतिदिनस्य अर्थोपार्जनं, प्रतिदिनं भोजनं। तथा अस्माभिः विचार्यते, गुर्जरभाषायाम् अस्ति तादृशं। रोजनु कमावु, रोजनु खावु, प्रतिदिनस्य तत् प्रतिदिनस्य एतत् ज्ञानोपार्जनं, धनोपार्जनं न। सः प्रतिदिनं धनोपार्जनं करोति, कारणं मासान्ते धनं नागच्छति, किन्तु प्रतिदिनं अद्य कुत्रचित् अन्यत्र स्थाने गच्छति, द्वितीयदिवसे पुनः अन्यत्र गत्वा कार्यं कृत्वा 100 वा 500 यत्किमपि एकस्य दिवसस्य मूल्यं भवति, तद् मूल्यं प्राप्य पुनः तेन धनेन तस्य दिवसस्य यापनं करोति। तद्वद् अस्माभिरपि प्रतिदिनं प्रातः ज्ञानोपार्जनम्, एवं च प्रतिदिवसं भोजनं। प्रतिदिवसभोजनं नाम यद् ज्ञानं प्राप्तं तस्य ज्ञानस्य उपयोगेन तस्य दिवसस्य अनुभवः, तस्य दिवसस्य मुक्तिः। एवं प्रकारेण प्रतिदिनस्य मुक्तेः अनुभवः कर्तव्यः प्रतिदिनं। तर्हि भोक्तृत्वभावरहितः दिवसः गतः,
कर्तृत्वभावरहितः दिवसः गतः, अहंतारहितः दिवसः गतः, ममतारहितः दिवसः गतः, अर्थात् मया अद्य मुक्तेः अनुभवः कृतः। यद् मुक्तिः एतादृशी भवति तर्हि एकस्य दिवसस्य अनुभवः कर्तव्यः आदौ अस्माभिः। तदेव विचारणीयं, तदेव चिन्तनीयं, तदेव कल्पनीयं यत् अद्य अहम् एकदिनस्य इदम् अनुष्ठानं करोमि। अनेन अनुष्ठानेन कः अनुभवः, कीदृशी अनुभूतिः, कीदृशी चित्तवृत्तिः, कीदृशी भावना, एतत् सर्वं विचिन्त्य पुनः द्वितीयदिवसे द्वितीयवारं प्रयत्नः कर्तव्यः। यथा प्रतिदिनम् अस्माभिः स्नानं क्रियते, प्रतिदिनं ध्यानं साधना सन्ध्यावन्दनानि कर्माणि क्रियन्ते, तद्वद् इदमपि एकं नित्यकर्म अस्ति इति मत्वा अस्माभिः प्रतिदिनम् एतदपि कर्तव्यम्। तदर्थं शास्त्राणि सन्ति, तदर्थं भगवत्पादाः अत्र उपदिशन्ति, एवं च कथयन्ति। किं यत् मुक्तिं प्राहुस्तदिह मुनयो वासना तानवं यत् इति। या सूक्ष्मा वासना अस्ति सा सूक्ष्मा वासना अर्थादेव कर्तृत्व भोक्तृत्व भावयुता मनस्थितिः अर्थात् वासना। एतस्याः वासनायाः परित्यागेन एव मुक्तिलाभः। पश्चात् मुक्तिः करतले स्थिता। मुक्तिस्तु अस्माकं हस्ते वर्तते इति धिया। एवं प्रकारेण विचिन्त्य वासनात्यागपूर्वकं पुनर्जन्मनः कारणम् अस्माभिः नाशनीयम्। संसार हेतुः इति अत्र एकः शब्दः प्रयुक्तः। कर्तृत्वभावः भोक्तृत्वभावः अर्थात् संसारस्य हेतुः। पुनः यदि संसारे आगन्तव्यमस्ति चेदयं भावः रक्षणीयः, बहु उपयुक्तः अस्ति। एतस्य भावस्य आवश्यकता वर्तते, कर्तृत्वभावस्य भोक्तृत्वभावस्य। यदि पुनः शरीरं धृत्वा आगन्तव्यमस्ति चेत् न त्याज्यः अयं भावः, किन्तु नागन्तव्यमस्ति चेत् त्याज्यः। अस्तु, कालः सञ्जातः इति कृत्वा द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्य पूर्णं क्रियते। धर्मस्य विजयो भूयात् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।